वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृताचार्यः अस्मि। अद्य लघुमञ्जूषायां द्वितीयः पाठ्यांशः मया अध्याप्यते। तत्र ग्रन्थस्थः भागः एवं वर्तते। यदपि धातोः केवल व्यापारे एव इत्यारभ्य प्रत्ययार्थत्वासंभवाद् इत्यन्यत्र विस्तरः इति ग्रन्थ समाप्ति पर्यन्तं यः भागः वर्तते सः द्वितीयः पाठ्यांशः मया स्वीकृतः, सः इदानीं मया अध्याप्यते। अस्मिन् पाठ्यांशे एते मुख्याः अंशाः वर्तन्ते। अयि भोः, फलं व्यापारश्च धात्वर्थः इति वैयाकरणानां सिद्धान्तः। इदानीं प्राचीननैयायिकमतं निराक्रियते मञ्जूषायां। तत्र व्यापारमात्रं धात्वर्थः, फलं तु कर्मप्रत्ययार्थः इति जरन्नैयायिकमतं वर्तते, प्राचीननैयायिकानां मतं वर्तते। चैत्रः तण्डुलं पचति इति प्रयोगे फूत्कारादि व्यापारः यः वर्तते अधिश्रयणादारभ्य अधश्रयणपर्यन्तं यः व्यापारः वर्तते सः व्यापारः धात्वर्थः। तादृश व्यापारजन्यं यत् फलं विक्लित्तिः वर्तते तत्तु कर्मप्रत्ययार्थः इति किल तेषां मतं। चैत्रः तण्डुलं पचति इत्यत्र पच धातोः तादृश व्यापारः अर्थः। तण्डुलम् इत्यत्र या द्वितीया विभक्तिः वर्तते तस्याः विक्लित्तिरूपफलमर्थः। तत्र द्वितीया विभक्तिः कर्मप्रत्ययः किल। एवं चैत्रेण तण्डुलः पच्यते इत्यत्र कर्मणि तिङ् प्रत्ययः वर्तते। कर्मप्रत्ययः तस्य फलमर्थः इति प्राचीननैयायिकानां मतं वर्तते। एवं क्रियाजन्य फलशालित्वं च कर्मत्वमिति ते वदन्ति। तन्मतं अस्मिन् पाठ्यांशे निराक्रियते। एवं ग्रामं गच्छति इत्यत्र विभागस्य बोधापत्तिः, ग्रामं त्यजति इत्यत्र संयोगस्य च बोधापत्तिः प्राचीननैयायिकमते। एवं अनेकेषां सुप्रत्ययानां तिङ्प्रत्ययानां च फले शक्तिकल्पनापेक्षया धातोरेव फले शक्तिकल्पना उचिता। एवं कर्मकर्तृप्रयोगे तण्डुलः पच्यते स्वयमेव इत्यादौ फलस्य अवश्यं धातुवाच्यत्वम् आवश्यकम्। एवञ्च सर्वत्र फलस्य धातुवाच्यत्वसम्भवे कुत्रचित् फलस्य धातुवाच्यत्वं, कुत्रचित् फलस्य प्रत्ययवाच्यत्वम् इति कुतः अङ्गीकर्तव्यम्। एवं सामग्री प्रतिबद्ध्य प्रतिबन्धकभावे यत् लाघव गौरव विचारकरणं कृतं वर्तते तदत्यन्तं निष्फलं। सामग्री प्रतिबन्धकता ज्ञानस्य अनुपयोगात् इति विषयोऽपि अस्मिन् पाठ्यांशे मया विव्रियते। अपि च शाब्दानुमिति सामग्र्योः नाम शाब्दसामग्र्याः अनुमितिसामग्र्याश्च ज्ञानघटितत्वेन तयोः सामग्र्योः अनुभवसिद्धः समावेश एव दुर्घटः। किंच प्राचीननैयायिकैः किं वक्तव्यं? प्रत्ययार्थ फलवत्वं
కర్మత్వమితి ప్రత్యయార్థ ఫలవ్యధికరణ వ్యాపారవాచిత్వం సకర్మకత్వమితి చ వక్తవ్యం. తచ్చ భావయతి యాధయతి ఇత్యాది న్యంత సకర్మకేషు ధాతౌ అవ్యాప్తం సకర్మకత్వం అవ్యాప్తం ఏవం తత్కర్మణి చ కర్మత్వం అవ్యాప్తం. కుతః తత్ర ఫలస్య ధాత్వర్థత్వేనైవ అన్యలభ్యతయా ప్రత్యయార్థత్వ అసంభవాత్. అతః ప్రత్యయార్థ ఫలవత్వం కర్మత్వం తత్ర నైవ వక్తుం శక్యతే. ఏవం ప్రత్యయార్థ ఫలవ్యధికరణ వ్యాపార వాచిత్వ రూప సకర్మకత్వమపి తత్ర వక్తుం నైవ శక్యతే ఇతి ఏతే విషయాः అస్మిన్ పాఠ్యాంశే వర్తంతే. ఇదానీం అస్య పాఠ్యస్య ఉపోద్ఘాతः భవతాం సౌకర్యాయ సంక్షేపేణ మయా ఉచ్యతే. ప్రాచీన నైయాయికైః వ్యాపారమాత్రం ధాత్వర్థః ఫలం తు కర్మ ప్రత్యయార్థః ఇతి ఉచ్యతే. చైత్రస్తండులం పచతి ఇత్యత్ర పచధాతోః ఫూత్కారాది వ్యాపార ఏవ అర్థః. తండులం ఇత్యత్ర యా ద్వితీయా విభక్తిః కర్మ ప్రత్యయः వర్తతే తస్య విక్లిప్తి రూప ఫలమర్థః నతు ధాతోః. ఏవమేవ చైత్రేణ తండులః పచ్యతే ఇత్యత్రాపి యః కర్మార్థక తింగ్ ప్రత్యయः వర్తతే తస్యైవ ఫలమర్థః నతు ధాతోః ఇతి ప్రాచీన నైయాయిక మతం. ఏవమేవ క్రియాజన్య ఫలశాలిత్వం కర్మత్వమితి తే వదంతి. తత్ర క్రియాయాః ధాతుతః లభ్యత్వాత్ క్రియాయాః ప్రత్యయవాచ్యత్వం నాస్తి. ఏవం జన్యజనకభావः యः సంసర్గः వర్తతే క్రియాయాः ఫలస్య చ తాదృశ సంసర్గస్య జన్యజనకభావస్య సంసర్గవిధయా లబ్ధత్వాత్ సోపి సంసర్గः ప్రత్యయార్థः నాస్తి. అతః కేవలం ఫలమాత్రం శిష్టం కర్మత్వ పరిష్కారే క్రియాజన్య ఫలశాలిత్వం కర్మత్వం ఇది కర్మత్వ పరిష్కారే ఫలమాత్రం శిష్టం తత్ ఫలమేవ ప్రత్యయస్య తింగ్ ప్రత్యయస్య అర్థః ఇది నైయాయిక మతం. పరంతు తన్మతం అత్ర నిరాక్రియతే మంజూషాయాం. కుతః ఇత్యుక్తౌ గ్రామం గచ్చతి ఇత్యత్ర గమ్లు ధాతోః వ్యాపారः అర్థः ते वदन्ति किल. इदानीं ग्रामं गच्छति इत्यत्र तिङ् प्रत्ययस्य कर्तार्थः एवं वक्तव्यं. परन्तु व्यापारमात्रं धात्वर्थः इति वदतां प्राचीननैयायिकानां मते ग्रामं गच्छति इत्यत्र विभागस्य पूर्वदेश विभागस्य बोधः कुतो न भवति. यतः भवद्भिः किमुक्तं व्यापारमात्रं धात्वर्थः इत्युक्तम्. अयुभोः इदं भवद्भिः ज्ञातव्यं. गच्छति इत्यत्र यः व्यापारः त्यजति इत्यत्र यः व्यापारः सः एकः. गच्छति इत्यत्र उत्तरदेश संयोगानुकूलः सः व्यापारः, त्यजति इत्यत्र पूर्वदेश विभागानुकूलः सः व्यापारः. इदानीं फलस्य धातुवाच्यत्वं नास्ति, व्यापारमात्रस्य धातुवाच्यत्वम्. अयुभोः अत्र गच्छति इत्यत्र कर्मप्रत्ययः नास्ति. तत्र व्यापारस्य एकत्वेन क्रियायाः एकत्वेन विभागस्य बोधः कुतो न भवति. ग्रामं त्यजति इत्यत्र उत्तरदेशसंयोगस्य बोधः कुतो न भवति इति अयं दोषः प्राचीननैयायिकमते वर्तते. अर्थात् ग्रामं गच्छति इत्यर्थे ग्रामं त्यजति इति प्रयोगापत्तिः, ग्रामं त्यजति इत्यर्थे ग्रामं गच्छति इति प्रयोगापत्तिः. अपि च
అనేకేషాం సుప్రత్యయానాం తింగ్ప్రత్యయానాం చ ఫలే శక్తికల్పనాపేక్షయా ఏకస్య ధాతోరేవ ఫలే శక్తికల్పనా ఉచిత. ఏవం తండులః పచ్యతే స్వయమేవా ఇత్యత్ర కర్మకర్తృప్రయోగే ఫలస్య అవశ్యం ధాతువాచ్యత్వం స్వీకర్తవ్యం. ఏవంచ అర్ధజరతీయ అన్యాయత్వేన సర్వత్రాపి ఫలస్య ధాతువాచ్యత్వమస్తు. ఏవం సామగ్రి ప్రతిబధ్య ప్రతిబంధక భావే లాఘవ గౌరవ విచారకరణం యత్ వర్తతే తదత్యంతం నిష్ఫలం ఇత్యపి అస్మిన్ పాఠ్యాంశే నిరూప్యతే. నామ వ్యాపారమాత్రం ధాత్వర్థః ఫలం తు కర్మ ప్రత్యయార్థః ఇతి ప్రాచీననైయాయికమతే ఏవ లాఘవం వర్తతే. ఫల వ్యాపార ఉభయం ధాత్వర్థః ఇతి మతే గౌరవం వర్తతే ఇతి యత్ లాఘవ గౌరవ విచారः కృతः సహ అత్యంతం నిష్ఫలः ఇతి అస్మిన్ పాఠ్యాంశే నిరూప్యతే. తత్ర సామగ్రి ప్రతిబంధక జ్ఞానస్య అనుపయోగాత్ ఇతి. ఏవం శాబ్దానుమితి సామగ్ర్యోః జ్ఞానఘటితత్వేన తయోః అనుభవసిద్ధः సమావేశ ఏవ దుర్ఘటः ఇత్యపి ప్రతిపాద్యతే. కించ ప్రత్యయార్థ ఫలవత్వం కర్మత్వం ప్రత్యయార్థ ఫల వ్యధికరణ వ్యాపారవాచిత్వం సకర్మకత్వం ఇది భవద్భిః వక్తవ్యం. తచ్చ భావయతి యాధయతి ఇత్యాది న్యంత సకర్మకేషు తత్కర్మణి చ అవ్యాప్తమితి ప్రతిపాద్యతే. కుతః తత్ర ఫలస్య ధాత్వర్థత్వేన అన్యలభ్యతయా ప్రత్యయార్థత్వా సంభవాత్ ఇది. ధాతోః ఫలే వ్యాపారే చ శక్తిః ఇతి వైయాకరణమతం. అత్ర ప్రాచీననైయాయికానాం మతం ఏవం వర్తతే. ధాతోః వ్యాపారమాత్రే శక్తిః ఫలం తు కర్మప్రత్యయస్య అర్థః ఇతి. చైత్రస్తండులం పచతి ఇత్యత్ర కర్తృతిగంతస్థలే ద్వితీయావిభక్తేః ఫలమర్థః. పచధాతోః కేవలం వ్యాపారः అర్థः. చైత్రేణ తండులः పచ్యతే ఇత్యత్ర కర్మతిగంతస్థలే కర్మతింగ్ ప్రత్యయస్య ఫలమర్థः. ధాతోస్తు వ్యాపారమాత్రమర్థः. ఫలస్య కర్మ ప్రత్యయార్థత్వే కర్మణి ద్వితీయ ఇది సూత్రం ప్రమాణం, లః కర్మణి చ ఇది సూత్రం చ ప్రమాణం. కర్మణి ద్వితీయ విభక్తి విధీయతే. తత్ర కర్మణి ఇత్యస్య కర్మత్వే ఇత్యర్థః. కర్మత్వం నామ కిం? ఫలమేవ. క్రియాజన్య ఫలశాలిత్వం కర్మత్వం అర్థాత్ ఫలం. ఏవంచ ద్వితీయా విభక్తేః అర్థః ఫలమితి గమ్యతే. ఏవం లః కర్మణి చ భావే చ కర్మకేభ్యః ఇతి సూత్రే కర్మణి లకారः విధీయతే. తత్ర కర్మణి ఇత్యస్య కర్మత్వే ఇత్యర్థः. తదేవ ఉచ్యతే ఉభయత్ర. కర్మణి ద్వితీయా ఇత్యత్ర లః కర్మణి చ భావే చ కర్మకేభ్యః ఇత్యత్ర చ కర్మణి ఇత్యస్య కర్మత్వే ఇత్యర్థః. కర్మత్వం చ క్రియాజన్య ఫలశాలిత్వం. తత్ర క్రియాయాః ధాతునా గమ్యమానత్వాత్ క్రియాయాః ప్రత్యయవాచ్యత్వం నాస్తి. ఏవం యః జన్యజనకభావः సంసర్గः अस्ति, సాధ్యసాధనభావः సంసర్గः अस्ति, सोऽपि संसर्गविधया गम्यते इति कृत्वा तस्यापि प्रत्ययवाच्यत्वं नास्ति. अर्थात् केवलं फलमेव शिष्टं तदेव कर्मप्रत्ययस्य अर्थः. अनन्यलभ्यो हि शब्दार्थः इति न्यायः. अत्र अनन्यलभ्यं फलमात्रं कर्मप्रत्ययस्य अर्थः. एवञ्च चैत्रः तण्डुलं पचति इत्यत्र तण्डुलम् इत्यत्र द्वितीया विभक्तेः फलमर्थः तस्मिन् विक्लिप्तिरूपफले प्रकृत्यर्थस्य तण्डुलस्य वृत्तित्वसम्बन्धेन अन्वयः. तण्डुलवृत्ति यत् फलम् इति. एवं रीत्या
धातोः व्यापारमात्रे शक्तिः फलं तु कर्मप्रत्ययस्य अर्थः इति प्राचीननैयायिकानां मतं वर्तते। इदानीं प्राचीननैयायिकानां मतं निराक्रियते। फलस्य धातुवाच्यत्वाभावे ग्रामं गच्छति इत्यत्र विभागस्य ग्रामं त्यजति इत्यत्र संयोगस्य च बोधापत्तिः दोषः। तत्र व्याकरणशास्त्रे एवमुच्यते ग्रामं गच्छति इत्यत्र गम्लुधातोः उत्तरदेशसंयोगानुकूलव्यापारः अर्थः। उत्तरदेशसंयोगः अर्थः फलम् एवं तदनुकूलव्यापारोऽपि अर्थः। फलव्यापार उभयं गम्लुधातोः अर्थः। अतः ग्रामं गच्छति इत्यत्र उत्तरदेशसंयोगस्यैव शाब्दबोधविषयत्वं भवति। ग्रामं त्यजति इत्यत्र पूर्वदेशविभागानुकूलव्यापारः त्यजधातोः अर्थः व्याकरणशास्त्रे। अतः ग्रामं त्यजति इत्यत्र पूर्वदेशविभागस्यैव भानं शाब्दबोधे। इदानीं भवद्भिः किमुच्यते? धातोः फलवाच्यत्वम् अथवा फलवाचकत्वं नास्ति इति किल भवद्भिरुच्यते। एवञ्च ग्रामं तत्र इदं तु भवद्भिः ज्ञातव्यम् उत्तरदेशसंयोगजनकत्वं वा पूर्वदेशविभागजनकत्वं वा एकस्यामेव क्रियायां वर्तते। क्रिया तु एका। उत्तरदेशसंयोगजनिका वा पूर्वदेशविभागजनिका वा क्रिया एका। एवञ्च इदानीं प्राचीननैयायिकमते फलस्य धातुवाच्यत्वाभावे ग्रामं गच्छति इत्यत्र विभागस्य बोधः कुतो न भवेत्? ग्रामं त्यजति इत्यत्र उत्तरदेशसंयोगस्य बोधः कुतो न भवेत्? तत्र एकस्या एव क्रियायाः पूर्वदेशविभाग उत्तरदेशसंयोगजनकत्वात् इति अयं दोषः प्राचीननैयायिकमते वर्तते। अयि भोः एवं वदामः, अयं दोषः नास्ति। संयोगरूपफलबोधे गमिसमिभिव्याहारः कारणमिति वयं वदामः। विभागरूपफलबोधे त्यजिसमिभिव्याहारः कारणमिति वयं वदामः। एवञ्च ग्रामं गच्छति इत्यत्र त्यजिसमिभिव्याहारः नास्ति इति कृत्वा विभागरूपफलबोधः न भवति। ग्रामं त्यजति इत्यत्र गमिसमभिव्याहारस्य अभावात् संयोगस्य च बोधः न भवति इति वदामः। को दोषः इत्युक्तौ एवं सति गौरवमेव दोषः। तत्तत् फलबोधे तत्तद् धातुसम्भविव्याहारः कारणमिति भवद्भिर्वक्तव्यम्। अस्माकं मते वैयाकरणानां मते तु फलस्य व्यापारस्य च धातुवाच्यत्वं वर्तते इति कृत्वा नेदं गौरवम् अस्माकं मते। अपि च त्यागो गमनं त्यजति गच्छति इति प्रयोगापत्तिः। कुतः? तत्र इदानीमेव मया उक्तम् उभयत्र त्यजधातौ वा गमधातौ वा एकैव क्रिया भासते इति मया उक्तम्। अतः क्रियायाः साम्यं वर्तते इति कृत्वा त्यागः गमनं त्यजति गच्छति इत्यादि प्रयोगापत्तिः दोषः। फलस्य वाच्यत्वे तु फलस्य भिन्नत्वात् त्यागः इत्यत्र फलमन्यत् गमनम् इत्यत्र फलमन्यत्। अतः त्यागो गमनमिति प्रयोगापत्तिः नास्ति। एवमेव त्यजति इत्यत्र फलमन्यत् गच्छति इत्यत्र फलमन्यत्। अतः फलभेदात् त्यजति गच्छति इति प्रयोगस्य आपत्तिः नास्ति। अतः प्राचीननैयायिकमते अयम् अपरः दोषः। अयि भोः, कर्मप्रत्यय असमभिव्याहृतस्थले धातोः फलावच्छिन्नव्यापारे शक्तिरिति वदामः। त्यागो गमनं
त्यजति गच्छति इत्यादि विषये अत्र कर्मप्रत्यय असमभिव्याहारः वर्तते। अतः अत्र धातोः किं वदामः वयं फलावच्छिन्नव्यापारे शक्तिरिति वदामः। अतः दोषो नास्ति। इत्युक्तौ अर्धजरतीयस्य अन्यायत्वात् कर्तृप्रत्यय समभिव्याहृतेपि तथोक्तेः उचितत्वात्। नाम चैत्रस्तण्डुलं पचति इत्यत्रापि धातोः फलावच्छिन्न व्यापारे एव शक्तिरस्तु। कुतः व्यापारमात्रे शक्तिः? कर्मप्रत्ययस्य फलमर्थः इति कुतः वक्तव्यम्? अर्धजरतीयस्य अन्यायत्वात् सर्वत्रापि कर्मप्रत्यय समभिव्याहृतस्थले वा भवतु, कर्मप्रत्यय असमभिव्याहृतस्थलं वा भवतु, कर्तृप्रत्यय समभिव्याहृते वा भवतु, सर्वत्रापि धातोः फलावच्छिन्नव्यापारे एव शक्तिरस्तु। अतः प्राचीननैयायिकमतं नैव स्वीकर्तव्यम्। प्राचीननैयायिकानां मतम् एवं वर्तते, व्यापारमात्रं धात्वर्थः फलं तु कर्मप्रत्ययार्थः इति। तन्मतम् इदानीं निराक्रियते अस्माभिः। तत्र ग्रामं ग्रामाय वा गच्छति इति प्रयोगः। गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ चेष्टाया मनध्वनि इति शास्त्रम्। गत्यर्थकर्मणि द्वितीया विभक्तिः विहिता, चतुर्थी विभक्तिरपि विहिता। अत्र कर्मार्थकप्रत्ययः इत्युक्तौ द्वितीया भवति, चतुर्थी विभक्तिरपि भवति। एवं स्वसुराज्जिह्रेति इत्यादौ ल्यब्लोपे कर्मण्यधिकरणे च इति वार्तिकेन स्वसुरशब्दात् कर्मवाचकात् पंचमी विभक्तिः विहिता। अत्र कर्मार्थकप्रत्ययः इत्युक्तौ पंचमी विभक्तिः। एवं अधीति व्याकरणे इत्यत्र तस्येन् विषयस्य कर्मण्युपसंख्यानम् इति वार्तिकेन कर्मार्थक व्याकरणशब्दात् सप्तमी विभक्तिः विहिता। व्याकरणे इति अत्र कर्म सप्तमी विभक्तेः अर्थः। एवञ्च केवलं द्वितीया विभक्तेरेव कर्मणि शक्तिः इति नास्ति। द्वितीया विभक्तिरेव कर्मणि न विधीयते, अन्या अपि विभक्तयः कर्मार्थे विधीयन्ते। तत्र सर्वत्रापि भवद्भिः फले शक्तिः वक्तव्या। केवलं द्वितीया विभक्तेरेव न, अन्यासामपि विभक्तीनां फले शक्तिः भवद्भिः अङ्गीकर्तव्या। एवञ्च अनेकेषाम् इदमेव नास्ति, तत्र पचति, पक्ष्यते, पक्ववान्, पाकः, पाचकः इत्यादि रीत्या अनेके प्रत्ययाः वर्तन्ते। तत्र इदानीं किं भवति तत्र एते एव इति नास्ति। तिङ्प्रत्ययाः मया ये तिङ्प्रत्ययाः उक्ताः ते कर्तरि अपि विहिता वर्तन्ते, परन्तु कर्मार्थे तत्रैव विहिताः प्रत्ययाः अपि बहवः वर्तन्ते। अतः अनेकेषां सुपाम् अनेकेषां तिङाञ्च फले शक्तिकल्पनायां गौरवं दोषः प्राचीननैयायिकमते। तत्र सर्वत्र धातोरेव फले शक्तिकल्पनायाम् अत्यन्तं लाघवं वर्तते। अतः व्यापारमात्रे धातोः शक्तिः, फलं तु कर्मप्रत्ययार्थः इति प्राचीननैयायिकमतं नैव आदर्तव्यम्। अपि च प्राचीननैयायिकमते दोषः प्रदर्श्यते। तत्र तण्डुलः पच्यते स्वयमेव इत्यादौ कर्मकर्तृप्रयोगे
धातोः अवश्यं फलवाचकत्वं स्वीकर्तव्यं। तत्र इयं स्थितिः वर्तते। तत्र कर्तृव्यापारः धात्वर्थत्वेन अविवक्षितः। तत्र क्रियासौकर्यद्योतनाय कर्मनिष्ठः तण्डुलादिनिष्ठः यः व्यापारः सः धात्वर्थत्वेन विवक्षितः। तत्र कर्मणः तण्डुलादेः कर्तृत्वं वर्तते। तण्डुलः पचति इति, परन्तु तत्र लकारवाच्य तादृशस्थलीय लकारवाच्यकर्तुः कर्मवद्भावः अतिदिष्टः इति कृत्वा आत्मनेपदं यक् प्रत्ययः अतः पचति इति स्थाने पच्यते इति भवति। तण्डुलः पच्यते इति प्रयोगः। वस्तुतः तण्डुलः पचति इत्यर्थे। इदं तु मन्तव्यम् अस्माभिः। तत्र कर्मस्थक्रियाणां पत्यादीनां लकारवाच्यकर्तुः कर्मवद्भावातिदेशात् तण्डुलः पच्यते स्वयमेव इति प्रयोगः। इदानीं किमागतं? तत्र व्यापार एव धातोः वाच्यः न भवति, केवलं फलमात्रमर्थः। तत्र कर्मनिष्ठ फलमात्रवाचकः अयं धातुः। नाम किं भवति? फलस्यैव भाव्यत्वेन विवक्षायां व्यापारत्वमिति अस्माभिः मन्तव्यम्। एवञ्च फलस्य धातुवाच्यत्वं यदि नाङ्गीक्रियते तर्हि अयं प्रयोगः कथं वा घटते? पचते तण्डुलः स्वयमेव इति। अतः अत्र अस्मिन् स्थले फलस्य धातुवाच्यत्वम् अवश्यं स्वीकर्तव्यम्। एवञ्च अर्थजर्तीयस्य अन्यायत्वात् सर्वत्रापि फलस्य धातुवाच्यत्वं भवतु। इदानीं प्राचीननैयायिकमते नाम व्यापारमात्रं धात्वर्थः फलं कर्मप्रत्ययार्थः इति प्राचीननैयायिकमते किञ्चित् लाघवं वर्तते। फलावच्छिन्नव्यापारे धातोः शक्तिः यदि अङ्गीक्रियते तर्हि किञ्चित् गौरवं वर्तते इति कश्चन विचारः प्रस्तुतः मञ्जूषाग्रन्थे। नाम प्राचीननैयायिकमतमेव स्वीक्रियतां लाघवात् इति। तत्र ग्रन्थकारेण एवम् उच्यते, धातोः फलवाचकत्वे सति गौरवं वर्तते। कुतः? सामग्री प्रतिबध्य प्रतिबन्धकभावे गौरवं प्रसज्यते इति फलवाचकत्वं मास्तु धातोः इति ते वदन्ति। एवं रीत्या सामग्री प्रतिबध्य प्रतिबन्धकभावे यत् लाघव गौरव विचारकरणं तद् अत्यन्तं निष्फलमिति ग्रन्थकारेण उच्यते। कथं वा इति विवरणं दीयते मया। अयुभोः समाने विषये प्रत्यक्षसामग्री वर्तते, शाब्दसामग्री च वर्तते इति स्वीक्रियताम्। घटविषयक ज्ञानं प्रत्यक्षात्मकज्ञानजननेपि सामग्री वर्तते। घटविषयकज्ञानं शाब्दबोधात्मकज्ञानजननेपि सामग्री वर्तते। घटविषयक प्रत्यक्षजननीय सामग्री का? इंद्रियादिकं, चक्षुः,
एवं रीत्या तत्तदिन्द्रियादिकं सामग्री। घटविषयक शाब्दबोधजनने सामग्री का भोः पदपदार्थयोः उपस्थितिः योग्यताज्ञानम् इत्यादिकम्। इदानीं पश्यन्तु, समाने विषये प्रत्यक्षसामग्री वर्तते, शाब्दसामग्री च वर्तते। कः बोधः जायते, कीदृशं ज्ञानं जायते इत्युक्तौ शास्त्रे इदम् उच्यते, तर्कशास्त्रे इदम् उक्तं वर्तते, समाने विषये प्रत्यक्षसामग्री प्रबला इति। सामग्रीद्वयस्य सत्त्वेपि प्रत्यक्षसामग्र्याः प्राबल्यात् प्रत्यक्षात्मकमेव ज्ञानं जायते। तत्र शाब्दसामग्र्या शाब्दज्ञानं नैव जायते इति ते वदन्ति। यदि भिन्नविषयकत्वं प्रत्यक्षसामग्री अस्ति, शाब्दसामग्री अस्ति, विषयस्तु यदि भिन्नः स्यात् तदानीं शाब्दसामग्री एव प्रबला, प्रत्यक्षात्मकं ज्ञानं नैव जायते इति एकः विषयः। अपरः विषयः मया उच्यते, भोः अनुमितिसामग्री वर्तते, शाब्दसामग्री च वर्तते। पश्यन्तु, तत्र पर्वते वन्यनुमिति जनने अनुमितिसामग्री वर्तते, हृदे वन्यभाव शाब्दबोधजनने शाब्दसामग्री च वर्तते इति स्वीक्रियताम्। नाम भिन्नविषयकत्वं स्वीक्रियताम्। अनुमितिसामग्री वर्तते, शाब्दसामग्री च वर्तते, भिन्नविषयकत्वम् अत्र वर्तते इति स्वीक्रियताम्। अत्र इदानीमेव मया उक्तं, पर्वते वन्यनुमितिजनने अनुमितिसामग्री वर्तते, हृदे वन्यभावबोधजनने शाब्दसामग्री च वर्तते। किं ज्ञानं जायते इत्युक्तौ शास्त्रे एवमुच्यते, भिन्ने विषये अनुमितिसामग्री प्रबला इति। तत्र पर्वते वन्यनुमितिरेव जायते, अनन्तरमेव हृदे वन्यभावविषयक शाब्दज्ञानं जायते इति। अयि भोः, यदि समानविषयकत्वं स्यात्, पर्वते वन्यनुमितिजनने अनुमितिसामग्री वर्तते, पर्वते एव वन्य शाब्दबोधजनने अपि शाब्दसामग्री वर्तते, किं ज्ञानं जायते समानविषयकत्वे इत्युक्तौ शाब्दसामग्री प्रबला इति शास्त्रे उच्यते। तदानीं समानविषयकत्वे शाब्दसामग्र्याः प्राबल्यं, नाम अनुमितिसामग्रीं प्रति शाब्दसामग्र्याः प्रतिबन्धकत्वम्। एवञ्च किम् आगतं, नाम इदं यदि स्पष्टतः ज्ञायते चेदेव उपरि ग्रन्थः स्पष्टतः ज्ञायते। अतः इदं भवद्भिः ज्ञातव्यं। किम् आगतं, समाने विषये अनुमितिसामग्रीं प्रति शाब्दसामग्र्याः प्रतिबन्धकत्वम् इत्यागतम्। इदानीं धातोः यदि फले अपि शक्तिः स्वीक्रियते, नाम फलावच्छिन्नव्यापारे यदि शक्तिः स्वीक्रियते तदानीं गौरवं भवति। यदि धातोः व्यापारमात्रे शक्तिः, फलं तु यदि कर्मप्रत्ययार्थः भवति तदानीं लाघवं वर्तते इति इदानीं मया निरूप्यते। इदानीं फलावच्छिन्नव्यापारे धातोः यदि शक्तिः अङ्गीक्रियते तर्हि गौरवं कथमित्युक्तौ, ग्रामं गच्छति इत्यादि वाक्यज्ञानघटित शाब्दसामग्र्याः समानविषयक अनुमितिं प्रति प्रतिबन्धकत्वं वक्तव्यं। वाक्यज्ञानघटित शाब्दसामग्र्याः इति तादृशप्रतिबन्धकता शरीरे किं वक्तव्यं, फलावच्छिन्न व्यापारविषयक धातुजन्योपस्थितेरपि अंतर्भावः वक्तव्यः। यतः ग्रामं गच्छति इति वाक्यज्ञानघटित शाब्दसामग्री किल, गौमुलधातुः वर्तते, धातोः
फलावच्छिन्न व्यापारे शक्तिः भवद्भिः अंगीक्रियते तदानीं फलावच्छिन्न व्यापार विषयक धातुजन्योपस्थितेरपि प्रतिबंधकता शरीरे अंतर्भावः आगतः। इदानीम् उपस्थितेः फलनिष्ठ प्रकारता निरूपित व्यापारनिष्ठ विशेषताशालित्वेन निवेशः कर्तुं शक्यते। एवं व्यापारनिष्ठ विशेषता निरूपित फलनिष्ठ प्रकारताशालित्वेनापि निवेशः कर्तुं शक्यते। विनिगमकं नास्ति। एवञ्च द्विविध रूपेण उपस्थितिः निवेशनीया भवति। एवञ्च सामग्र्याः द्वैविध्येन नाम ग्रामं गच्छति इति शाब्दबोधे शाब्दबोधजनने सामग्र्याः द्वैविध्येन सामग्रीनिष्ठ प्रतिबन्धकताया अपि अनुमितिं प्रति द्वैविध्यात् नवीनमते गौरवम् अधिकं। नाम नव्यनैयायिकमते फलावच्छिन्न व्यापारे शक्तिः इत्युक्तौ इदं गौरवं भवति। इदानीं प्राचीनमते तु द्वितीयाजन्य फलोपस्थितेः सामग्र्याम् अन्तर्भावः। एवञ्च सामग्री एकविधा इति कृत्वा सामग्रीनिष्ठ प्रतिबन्धकताया अपि एकविधत्वम् इति कृत्वा प्राचीननैयायिकमते लाघवं वर्तते इति प्राचीननैयायिकमतमेव स्वीक्रियताम् इति एकः पूर्वपक्षः आगतः। वस्तुतः एवं रीत्या प्राचीननैयायिकमते लाघवं वक्तुं नैव शक्यते। यतः समाने विषये अनुमितिसामग्रीं प्रति शाब्दसामग्री प्रतिबन्धिका प्रबला इति किल भवद्भिरुक्तम्। समाने विषये अनुमितिसामग्रीं प्रति शाब्दसामग्री प्रतिबन्धिका इत्येतादृश प्रतिबन्धकता ज्ञानस्य कुत्र उपयोगः भोः? एतादृश बाधकालेपि यदि सामग्री वर्तते तर्हि ज्ञानं जायते एव। यदि शाब्दसामग्री वर्तते यदि अनुमितिसामग्री वर्तते ज्ञानद्वयं जायते एव। परन्तु यत् ज्ञानं सदोषसामग्रीजन्यं तत्र अप्रामाण्यग्रहः जायते। अतः सामग्र्योः परस्परं प्रतिबद्ध्य प्रतिबन्धकभावः नैव कल्पनीयः। अतः प्राचीननैयायिकमते नाम धातोः व्यापारमात्रे शक्तिः फलं तु कर्मप्रत्ययार्थः इति प्राचीननैयायिकमते लाघवं वर्तते। फलावच्छिन्न व्यापार वादिनां मते तु गौरवं वर्तते इति भवद्भिः नैव मन्तव्यम्। अतः प्राचीननैयायिकमते लाघवं प्रदर्शयितुं नैव शक्यते। एवं रीत्या सामग्र्योः प्रतिबद्ध्य प्रतिबन्धकभावे लाघव गौरव विचारकरणं यत्कृतं तत् अनुमिति परामर्श कार्यकारण भावादि लाघव गौरव विचारकरणवत् निष्फलं काकदन्त विचारकरण सदृशं भवति। तत्र न्यायशास्त्रे पर्वतो वन्यमान् इत्यादि अनुमितिं प्रति वह्निव्याप्य धूमवान् पर्वतः इति विशिष्ट परामर्शः कारणमिति नैयायिका वदन्ति। तत्र विशिष्ट परामर्शः नाम वह्निव्याप्य धूमवान् पर्वतः इति ज्ञानं वह्निव्याप्यो धूमः इति व्याप्तिज्ञान तादृश परामर्शजनने वह्निव्याप्यो धूमः इति व्याप्तिज्ञानम् आवश्यकम्। एवं पर्वतो धूमवान् इति पक्षधर्मता ज्ञानमपि आवश्यकम्। एतादृश ज्ञानद्वयेन विशिष्ट परामर्शः वह्निव्याप्य धूमवान् पर्वतः इति ज्ञानं जायते। तादृश परामर्शः कारणं तत्र अनुमितिं प्रति कारणम् इति विशिष्ट परामर्शस्य कारणत्वं वदन्ति। तत्र किमुच्यते? तत्र अवश्यं व्याप्तिज्ञानेन तत्र भाव्यं पक्षधर्मता ज्ञानेन भाव्यं तदानीमेव विशिष्ट परामर्शस्य उत्पत्तिः भवति। एवञ्च तयोरेव व्याप्तिज्ञान पक्षधर्मता ज्ञानयोरेव अनुमितिकारणत्व संभवे विशिष्ट परामर्शस्य कारणत्वं कुतः स्वीकर्तव्यं? गौरवं भवति इति तत्र कश्चन
लाघवगौरवविचारः कृतः सोऽपि अत्यन्तं निष्फलः। यतः तत्र अनुमितेः परामर्शस्य च कार्यकारणभावः एव नास्ति। लाघवगौरवविचारस्य प्रसक्तिः कुत्र अस्ति? तद्वदेव अत्रापि लाघवगौरवविचारकरणम् अत्यन्तं निष्फलम्। किञ्च शाब्दसामग्री अनुमितिसामग्री च यदा एककाले वर्तते तदनन्तरकाले शब्दबोधः भवति वा अनुमितिर्वा भवति वा इति किल इदानीं प्रश्नः। इदानीं सामग्र्योः एककालवर्तमानत्वमेव कथं? तत्र शाब्दसामग्री का? पदपदार्थोपस्थितिः, योग्यता, ज्ञानम् इत्यादिकं किल ज्ञानघटितं। तत् शाब्दसामग्री ज्ञानघटितम्, अनुमितिसामग्री च ज्ञानघटितं। तत्र व्याप्तिज्ञानम् आवश्यकं, पशधर्मताज्ञानम् आवश्यकं, ज्ञानघटितम्। एवञ्च ज्ञानघटितद्वयोः ज्ञानयोः एककाले वर्तमानत्वं तु नैव अङ्गीक्रियते। तत्र किमुक्तं? युगपज्ञानानुत्पत्तेः मनोलिङ्गतया उक्तं वर्तते शास्त्रे। तत्र अनेकेन्द्रियैः विषयेण साकं सम्बन्धः वर्तते। कीदृशं ज्ञानं? तत्र चाक्षुषं, श्रावणम्, अन्यत् सर्वं ज्ञानम् एकस्मिन् काले भवति वा? न भवति, क्रमेण भवति इति तत्र उच्यते। तत्र येन इन्द्रियेण मनसा साकं सम्बन्धः भवति तादृश इन्द्रियजन्यमेव ज्ञानं भवति इति। युगपत् अनेकज्ञानानाम् उत्पत्तिः नैव भवति इति। इदानीं शाब्दसामग्री अनुमितिसामग्री च ज्ञानस्वरूपा इति किल ज्ञानघटितत्वेन तयोः एककाले स्थितत्वं कथं वा वक्तुं शक्यते? अतः प्रसक्तिरेव नास्ति। शाब्दसामग्र्याः अनुमितिसामग्र्याश्च एककालवर्तमानत्वमेव नास्ति इत्युक्तौ तयोः ज्ञानयोः शाब्दस्य अनुमितेश्च एककाले आपत्तिरेव नास्ति। अतः अनयोः सामग्र्योः आञ्जस्येन अनुभवसिद्धः समावेश एव दुर्घटः। अतः एवं रीत्या सामग्र्योः प्रतिबन्धकभावम् आधृत्य लाघवगौरवविचारकरणम् अत्यन्तम् असमञ्जसम्। अपि च प्राचीननैयायिकमते दोषः प्रदर्श्यते। व्यापारमात्रं धात्वर्थः फलं तु कर्मप्रत्ययार्थः इति वदतां प्राचीननैयायिकानां मते अयं दोषः अस्ति। तैः एवं वक्तव्यं, धात्वर्थान्वित प्रत्ययार्थ फलाश्रयत्वं कर्मत्वम् इति वक्तव्यम्। एवं प्रत्ययार्थ फलव्यधिकरण व्यापारवाचकत्वं सकर्मकत्वम् इति च वक्तव्यम्। इदानीं तादृशकर्मत्वस्य तादृशसकर्मकत्वस्य च अव्याप्तिदोषः इदानीं प्रदर्श्यते। अयोः घटं भावयति, पुरुषं एधयति इत्यादि प्रयोगाः। तत्र भूधातोः कः अर्थः इति इदानीम् अस्माभिः ज्ञातव्यम्। प्राचीननैयायिकाः किं वदन्ति? व्यापारमात्रं धात्वर्थः फलं कर्मप्रत्ययार्थः इति वदन्ति किल। इदानीं व्यापारमात्रं धात्वर्थः इति वदतां प्राचीननैयायिकानां मतेपि भूधातोः व्यापारः अर्थः वक्तव्यः। कः व्यापारः? उत्पत्तिः। उत्पत्तिः कथं व्यापारः भवति इत्युक्तौ उत्पत्तेः भाव्यत्वेन विवक्षा क्रियते, साध्यत्वेन विवक्षा क्रियते। एवं याधयति चत्र वृद्धेरेव व्यापारत्वेन भानं सैव वृद्धिः अत्र धातुवाच्या भवति, सैव व्यापारः। एवम् असधातुविषयेपि सत्ता अर्थः सत्ता एव तत्र सत्ता फलमित्युच्यते। सत्ता एव व्यापारत्वेन भासते इति कृत्वा
सत्तायाः धातुवाच्यत्वम्। यतः धातोः व्यापारे शक्तिः इति वदद्भिरपि एवम् अवश्यं वक्तव्यम्। इदानीं भूधातोः उत्पत्तिः व्यापारः अर्थः इत्युक्तौ उत्पत्तिः अर्थः, एधधातोः वृद्धिः अर्थः स एव व्यापारः इति आगतं किल। निजन्तस्थले तादृश उत्पत्त्यनुकूलव्यापारः निजन्तस्य अर्थः भावी इति। एवम् एधि इत्यस्य वृद्ध्यनुकूलव्यापारः निजन्तस्य अर्थः। इदानीं पश्यन्तु, या उत्पत्तिः व्यापारत्वेन स्वीकृता सा उत्पत्तिः इदानीं फलरूपेण संपन्ना। यतः उत्पत्त्यनुकूलव्यापारः निजन्तधातोरर्थः। इदानीम् उत्पत्तिः व्यापारः नास्ति, फलमिति भवद्भिः ज्ञातव्यम्। एवमेव एधयति पुरुषम् एधयति इत्यत्र इतः प्राक् केवल एधधातोः वृद्धिः अर्थः सा च वृद्धिः व्यापारत्वेन विवक्षिता। इदानीं सा वृद्धिः इदानीं फलत्वमापन्ना, यतः वृद्ध्यनुकूलव्यापारः नियन्तस्य अर्थः। एवञ्च इदानीं फलस्य धातुवाच्यत्वम् आगतं। भावी इत्यत्र एधि इत्यत्र धातुवाच्यत्वम् आगतम्। एवञ्च घटं भावयति इत्यत्र भावी इति सकर्मकः इति भवद्भिः मन्तव्यं। केवलभूधातुः अकर्मकः, भावी इति ण्यन्तस्तु सकर्मकः। एवं केवल एधधातुः अकर्मकः, एधि इति ण्यन्तस्तु सकर्मकः। एवञ्च अत्र फलस्य प्रत्ययार्थत्वं नास्ति, धातुवाच्यत्वमेव। एवञ्च प्रत्ययार्ध फलव्यधिकरण व्यापारवाचित्वरूप सकर्मकत्वम् अत्र अव्याप्तं, भावी इति ण्यन्तधातौ अव्याप्तम्। एवं कर्मत्वमपि भवद्भिः किमुक्तं, धात्वर्थान्वित प्रत्ययार्थ फलवत्वं कर्मत्वम् इति उक्तम्। अत्र प्रत्ययार्थः फलं नास्ति, धात्वर्थ एव फलं। घटं भावयति इत्यत्र, अतः घटरूप पदार्थे कर्मत्वपरिष्कारस्य अव्याप्तिः, कर्मलक्षणस्य अव्याप्तिः इति अयं दोषः प्राचीननैयायिकमते। अत्र फलमपि प्रत्ययार्थः इति भवतु इति नैव वक्तव्यम्, आख्यातार्थः भवतु इति नैव वक्तव्यम्। तत्र फलस्य धात्वर्थत्वेन अन्यलभ्यतया प्रत्ययार्थत्वं वक्तुं नैव शक्यते। अतः अवश्यं तत्र फलस्य धात्वर्थत्वं वक्तव्यमेव। अतः एतादृश भावयति एधयति इत्यादि स्थलेषु प्राचीननैयायिकोक्तं सकर्मकत्वं कर्मत्वं च अव्याप्तम्। अतः प्राचीननैयायिकमतं नैव आदर्तव्यम्।